अस्मद्गुरुपरम्परायै नमो नमः। श्रियः कान्तोऽनन्तो वरगुणगणैकास्पदवपुः हताशेषावद्यः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो नतजनदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्यामुस्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदान्तस्थवेदान्तार्थः प्रकाश्यते। वेदान्तदीपे प्रथमाध्यायस्य प्रथमपादस्य प्रथमं सूत्रं तत्र अवतरणिकाभागः पञ्चमो वर्गः। अथ एकत्वापत्तिवेलायामपि भोक्तृभोग्यनियन्तृशक्तित्रयम् अवस्थितम् इति चेत् किमिदं शक्तित्रयशब्दवाच्यम् इति विवेचनीयम्। सन्मात्रग्राहि ब्रह्मवादः तद्ब्रह्म एकमेव सत्यम् अन्यत् सर्वं मिथ्याभूतम् इत्येवं रूपेण उच्यते। परन्तु तस्मात् सृष्टिः कथम् एकमेव भवति चेत् चेतनः अचेतनः इत्येवं रूपेण अंशद्वयं तु ईश्वरे भवेदेव खलु। अतः तत्तादृश आक्षेपस्य कृते उत्तरं प्रयच्छन्तः सन्मात्रब्रह्मवादिनः एवमपि चिन्तनं कर्तुं शक्नुयुः। तत् ब्रह्म तु सन्मात्रम् एकमेव, तस्मिन् शक्तित्रयं वर्तते। नाम शक्तित्रयविशिष्टं तद्ब्रह्म एकं, तदेव सच्छब्दवाच्यं सन्मात्रग्राही, तदेव ब्रह्मपदवाच्यं। किं तत् शक्तित्रयं? तत्र भोक्ता भोग्यम एवं च नियंता। शक्तित्रयरूपेण ब्रह्म भोक्तृत्वं भोग्यत्वं नियंतृत्वम् इत्येवं रूपेण शक्तित्रयम्। एतादृश शक्तित्रयं तस्मिन् एकस्मिन् ब्रह्मणि अवस्थितम् इत्येवं रूपेण यदि उच्यते तस्मात् सृष्टिः विशेषणरूपेण उच्यते वा? तदेव तदेव पृच्छन्ति। विशेषणमिति आयाति चेत् पुनः अन्यत् एकं तत्त्वम् आगतमेव सप्रकारः इत्येवं रूपेणापि आगच्छति। तत्सर्वं सिद्धान्तदृष्ट्या तत्कृते प्रत्युत्तरादिकं तद्विषये आक्षेपादिकं भवत्येव। परन्तु तदीयम् उपपादनं यद्वर्तते तत्र इदं भोक्तृ भोग्य नियन्त्र इति शक्तित्रयं तस्मिन् अवस्थितम् इति चेत् तदानीम् इदानीं तत् शक्तित्रयं कीदृशम् इति वक्तव्यं। तत् शक्तित्रयमेव ब्रह्म वा, शक्तित्रयविशिष्टं तद् ब्रह्म वा, अथवा शक्तित्रयम् इत्याकारकं तस्य विशेषणरूपेण भवति वा, तत् शक्तित्रयं सर्वथा अन्यदेव वा तदेव वा तत् इति सर्वमपि तत्र आक्षेपादिकम्। अतः पृच्छन्ति आदौ शक्तित्रयम् इत्याकारकम् उच्यते खलु, तत् शक्तित्रयशब्दवाच्यं किम् इत्येवं रूपेण विवेचनीयम्। यदि सन्मात्रस्य एकस्यैव भोक्तृभोग्यनियन्तृरूपेण परिणामसामर्थ्यशक्तित्रयशब्दवाच्यं परिणामसामर्थ्यं शक्तित्रयवाच्यं नाम प्रपञ्चरूपेण परिणामः भवति। सन्मात्रब्रह्मतत्त्वस्यैव परिणामः प्रपञ्चरूपेण भवति। प्रपञ्चे चेतनः अचेतनः एवं च ईश्वरश्च वर्तते। ईश्वरः किं करोति? नियमनं करोति। चेतनः किं करोति? स्वभावेन परिणतो भवति। अचेतनं किं करोति? स्वरूपेण परिणतं भवति। स एव अयं प्रपञ्चः विस्तारः इत्येव विस्तृतः प्रपञ्चः इत्येवं रूपेण उच्यते। तर्हि तत् सच्छब्दवाच्यं किं? शक्तित्रयरूपमिति उच्यते। तर्हि शक्तित्रयमिति चेत् चेतन अचेतन ईश्वरस्य नियन्ता खलु।
नियन्त्ररूपेण यः परिणामः लोके भवति तत्परिणामसामर्थ्यमेव शक्तित्रयं वा इति पृच्छति। किं तत् शक्तित्रयं? भोक्तृभोग्यनियन्त्ररूपेण परिणामसामर्थ्यं शक्तित्रयशब्दवाच्यम् इति यदि तर्हि एवं तर्हि मृत्पिण्डस्य शरावादिपरिणामसमर्थस्य तदुत्पादकत्वमिव ब्रह्मणः ईश्वरादीनाम् उत्पादकत्वम् इति। परिणामसामर्थ्यम् इत्येवं रूपेण उच्यते चेत् तत्र मृत्पिण्डदृष्टान्तः अपि दत्तः। सदैव सौम्येदमग्र आसीत् एकमेवाद्वितीयं यथा सौम्य एकेन मृत्पिण्डेन सर्वं मृण्मयं विज्ञातं स्यादिति खलु उच्यते। सो तदानीं किमभूत्? अयं प्रपञ्चः मृत्पिण्डसदृशपरिणामः इति खलु उच्यते। इदानीं चेतन अचेतन नियन्तृपरिणामसामर्थ्यमेव शक्तित्रयम् इत्येवं रूपेण उच्यते चेत् अत्रापि घटः शरावः इत्यादिरूपेण परिणामो भवति, तत्सामर्थ्यम् इत्येवं रूपेण उच्यते। तत्सामर्थ्यं तु कुत्र अस्ति? कुलाले वर्तते। तर्हि भोग्यः भोक्ता एवञ्च रूपेण नियन्ता नियन्तृरूपेण विद्यमानसामर्थ्यस्य आश्रयरूपेण अन्यमेव कमपि वक्तव्यं। तदानीम् अत्र चेतनः नियन्ता इत्येवं रूपेण ईश्वरः इत्येवं रूपेण अपि न भवति। तत्सामर्थ्यम् इत्येवं रूपेण उक्तत्वात् अतः तद् दर्शयन्ति अत्र। एवं तर्हि ब्रह्मणि न भवति तत्सामर्थ्यं, केवलं कुलाले एव वर्तते। न मृत्पिण्डस्य परिणामसामर्थ्यं कुलाले भवति। एवञ्च प्रपञ्चपरिणामसामर्थ्यं किं रूपेण? भोक्ता भोग्यं नियन्तृरूपेण इत्युक्तं। तत्सामर्थ्यं कुत्र भवति? एतत् त्रिभिः अन्यस्मिन्नेव खलु भवेत्। यथा घटशरावादि भिन्ने तस्मिन् भवति तद्वदत्रापि वक्तव्यम्। अतः तद्वदति अत्र एवं तर्हि मृत्पिण्डस्य घटशरावादिपरिणामसमर्थस्य घटशरावादिपरिणामसमर्थस्य कस्य? तदुत्पादकस्य। तदुत्पादकः कः? कुलालः। यथा तदुत्पादकत्वं कुलाले भवति तद्वत् सामर्थ्यम् एतस्मिन् ईश्वरे ब्रह्मणः ईश्वरादीनाम् उत्पादकत्वं। ब्रह्मणः ईश्वरादीनाम् उत्पादकत्वम्। ईश्वरादीनाम् चेत् ईश्वरस्य चेतनस्य अचेतनस्य च परिणामसामर्थ्यं खलु उत्पादकत्वम् इत्येवं रूपेण स्यात्। यदि उत्पादकत्वम् इत्युच्यते तर्हि चेतनः अचेतनम् एवञ्च एष अचेतनम् एवञ्च ईश्वरः इत्याकारकः नित्यः इति न भवति, अनित्यत्वम् आयाति। एवञ्चेत् यदि शक्तित्रयात्मकम् इत्येवं रूपेण उच्यते ईश्वरादीनामपि उत्पादकत्वमेव स्यात्। उत्पादकत्वम् ईश्वरादीनाम् उत्पादकत्वम् अन्यस्मिन् इत्येवं रूपेण भवति चेत् तदानीम् एतेषाम् ईश्वरादीनाम् अनित्यत्वमेव तेषाम् अनित्यत्वमेव। तेषाम् इति चेत् चेतन अचेतन नियन्तॄणाम् अनित्यत्वमेव इत्यर्थः। अथ यदि अथ ईश्वरादीनां सूक्ष्मरूपेण अवस्थितिरेव शक्तिः। न शक्तिः इत्येवं रूपेण सामर्थ्यम् इत्येवं रूपेण न वदामः। ईश्वरः एवञ्च चेतनः अचेतनः एतेषां सूक्ष्मरूपेण अवस्थानं कुत्र? सन्मात्रवाच्ये तस्मिन् ब्रह्मणि। यतोहि सदैव सौम्येदम् अग्र आसीत् इत्येवं रूपेण इव प्रतिज्ञा। तदेव बहुस्यां प्रजायेया इत्येवं रूपेण बहु भवति। अतः तत् शक्तित्रयं शक्तित्रयशब्दवाच्यम् इत्येवं रूपेण उच्यते चेत् तस्य अयमभिप्रायः ईश्वरादीनां सूक्ष्मरूपेण अवस्थितिरेव शक्तिः। यदि इति उच्यते इत्युच्येत तर्हि तदतिरिक्तस्य सन्मात्रस्य ब्रह्मणः प्रमाणाभावात् तदभ्युपगमे च। इदानीं शक्तिः इति चेत् ईश्वरादीनां सूक्ष्मरूपेण अवस्थितिः।
सूक्ष्मरूपेण अवस्थितिं विहाय अन्यं कमपि वयं सच्छब्दवाच्यस्य अङ्गीकुर्मः वा न वदामः। सच्छब्दवाच्य सदैव सौम्येनमग्र आसीत् इत्यत्र सत् इत्यनेन उच्यमानं तत्परं ब्रह्म। यदि शक्तित्रयात्मकम् इत्येवं रूप शक्तिः इत्याकारकं यद्वर्तते तत् सूक्ष्मरूपेण अवस्थितिः इति उच्यते, तर्हि सूक्ष्मरूपेण अवस्थितिविशिष्टं तत् अतिरिक्तम् इत्यभूत्। किं सच्छब्दवाच्यं कुतः तस्मिन् एतत् शक्तित्रयं वर्तते। तदानीं सन्मात्रम् इत्याकारकम् एतेभ्यः त्रिभ्यः अपि अन्यत् इत्येवं रूपेण वक्तव्यं भवति। अतः वदति यदि तर्हि तदतिरिक्तस्य सन्मात्रस्य ब्रह्मणः प्रमाणाभावात् सन्मात्रस्य अतिरिक्तस्य प्रमाणं नास्ति। न तदभ्युपगमे च सन्मात्रम् एकम् एतेभ्यः अतिरिक्तम् एकं वर्तते इत्येवं रूपेण अङ्गीक्रियते चेदपि अयम् अभ्युपगम्यवादः अङ्गीकर्तुं न शक्यते। तथापि यदि अङ्गीक्रियते कथमपि अङ्गीक्रियते इत्येवं रूपेण उच्यते चेदपि अङ्गीकरणे कृतेपि दोषो भवति। अतः तदपि वदति अभ्युपगम्यवादं यत् अभ्युपगमे च तदुत्पाद्यतया ईश्वरादीनाम् अनित्यत्वप्रसङ्गाच्च। एवञ्च अङ्गीकरणं क्रियते चेदपि तत् शक्तित्रयं तेन एतद्भवति इत्यर्थः। तेन एतद्भवति इति चेत् पूर्वोक्तः यः आक्षेपः अस्ति अनित्यत्वस्य आक्षेपः सः भवत्येव। कुतः शक्तिः एव खलु उत्पादको भवति, उत्पादकः सः भवति। तर्हि एतत् शक्तित्रयं चैतन्यम् अचैतन्यं पश्यतु, तत्र स्पष्टयन्ति पश्यतु। सूक्ष्मरूपेण ईश्वरादीनाम् अवस्थानमेव इत्युक्तं तदेव उत्पादकं भवति इत्येवं रूपेण उच्यते। तस्मात् उत्पद्यते इति चेत् पूर्वं नासीत् इत्यर्थः। उत्पत्तिः इत्यभवति चेत् तस्य अनित्यत्वमेव। अतः ईश्वरादीनाम् अनित्यत्वप्रसङ्गाच्च त्रयाणां नामनुरूप अनर्ह सूक्ष्मदशापत्तिरेव प्राक् सृष्टेः एकत्वावधारणावसेया इति वक्तव्यम्। अतः सृष्टेः प्राक् तत् सूक्ष्मदशापन्नं कीदृशं तत् नामरूपविभाग अनर्ह काचन दशाविशेषः एव ईश्वरस्य। किं तत् सच्छब्दवाच्यं। सदेव इत्यत्र कारणावस्थामुच्यते। सा कारणावस्था या वर्तते सा ब्रह्मतत्त्वस्य सूक्ष्म अवस्था इत्येव वक्तव्यं। सूक्ष्म अवस्था सिद्धान्तिनाम् अभिप्रायः उच्यते। अतः सूक्ष्मदशा इत्येवं रूपेणैव वक्तव्यं। सा सूक्ष्मदशा कीदृशी इत्येवं रूपेण जिज्ञासायां सत्याम् अस्माभिः यदुक्तं स एव मार्गः भवद्भिः अपि आश्रयणीयः आपद्यते। सा दशा नाम्ना रूपेण च विभाग अनर्ह दशा शक्तित्रयविशिष्टा दशा इत्येवं रूपेण वक्तुं न शक्यते। शक्तित्रयविशिष्टा इत्येवं रूपेण उच्यते चेत् अन्ततो गत्वा सृष्टपदार्थानाम् अनित्यत्वं भवत्येव। तन्मध्ये अचेतनस्य कथमपि अनित्यत्वम् उच्यते चेदपि चेतनानाम् एवञ्च ईश्वरस्य च अनित्यत्वं तत्र सम्भवत्येव। अतः तद् कथमपि अस्माभिः तिरस्करणीयं चेत् तत् तस्मात् आक्षेपात् बहिरागन्तव्यं चेत् एतत् सच्छब्दवाच्यं यत् ब्रह्मतत्त्वं वर्तते तत् कारणावस्थं ब्रह्म इत्येवं रूपेण वक्तव्यं। तत्कारणावस्थञ्च ब्रह्म तदेव बहु भवति। कारणावस्थायां किं भवति इति चेत् सूक्ष्मदशा भवति तस्य। सा दशा नाम्ना रूपेण च विभज्य वक्तुम् अशक्या दशा। अतः तत्र चैतन्यशक्तिः अचैतन्यशक्तिः ईश्वरशक्तिः इत्येवं रूपेण ईश्वरशक्तिः च नियन्त्रितरूपशक्तिः इत्येवं रूपेण उपपादयितुम्
न शक्यते अतः स्पष्टयन्ति तदा पश्यन्तु त्रयाणां नामरूपविभाग अनर्ह सूक्ष्मदशापत्तिरेव त्रयाणाम् इति चेत् चिरचिरीश्वराणां त्रयाणां सूक्ष्मदशापत्तिरेव सा का इति चेत् सृष्टेः प्राग्विद्यमाना दशा सा पुनः कीदृशी इति चेत् एकत्व अवधारण अवसेया एकं सदैव अद्वितीयम् इत्येवं रूपेण अवगन्तुं योग्या अवधारणावसेया इति वक्तव्यं न तदा ब्रह्मात्मकत्वादेः ब्रह्मात्मकत्वात् एकत्वावधारणं विरुध्यते तदानीम् एकत्वावधारणस्य विरोधो नास्ति कुतः ब्रह्मात्मकं तत् एकमेव तत्त्वं चेतनेऽपि ब्रह्मतत्त्वम् अन्तर्यामिरूपेण वर्तते अचेतनांशेऽपि ब्रह्मतत्त्वम् अन्तर्यामिरूपेण वर्तते तद् अचेतने चेतने उभयत्रापि विद्यमानं तत् परं ब्रह्मतत्त्वम् एकमेव तत् एकम् इति वक्तुं किं कारणम् इति चेत् सूक्ष्मदशापन्नं कारणम् इत्येवं रूपेण उच्यमानं किमर्थम् इति चेत् सूक्ष्मदशापन्नं तत् सदैव इति किमर्थम् उक्तम् इति चेत् अन्येन केनापि शब्देन तद् वक्तुं न शक्तं भवति कुतः तत्कृते कोऽपि आकारो नास्ति तत्कृते कोऽपि किमस्ति रूपमपि नास्ति नामापि नास्ति अतः नामरूपविभाग अनर्हदशापन्नं तत् सच्छब्दवाच्यम् एकम् इत्येवं रूपेण उच्यते इत्यर्थः अंशत्रयवती इत्यादि रूपेण उच्यते चेत् पुनः एतादृशः क्लेशः भवति इत्यर्थः अतः सर्वावस्थावस्थितस्य चिदचिद्वस्तुनः सर्वावस्थावस्थितस्य चिदचिद्वस्तुनः कारणावस्थायामपि चिदचिद्वस्तु अस्ति कार्यावस्थायामपि वर्तते यदा च कारणं कार्यरूपेण परिणममाणं भवति तदानीमपि तत् अंशद्वयं वर्तते एव तत्र अतः सर्वावस्थावस्थितस्य चिदचिद्वस्तुनः सर्वत्रापि ब्रह्मशरीरत्वश्रुतेः कारणावस्थायामपि तत् चेतनम् अचेतनं वा ब्रह्मतत्त्वस्य कृते शरीरमेव भवति परन्तु सूक्ष्मं शरीरं तत् यदा च परिणममाणं भूत्वा अन्ततो गत्वा परिणतिं प्राप्नोति स्थूलस्वरूपं प्राप्नोति स्थूलमिति चेत् नाम्ना रूपेण च विभज्य उपपाद्यमानम् अवगम्यमानं भवति तदानीमपि तत्र किमपि ब्रह्मतत्त्वस्य शरीरिरूपेणैव अवस्थानम् चिदचिद्वस्तुनः ब्रह्मशरीरत्वं ब्रह्मतत्त्वस्य कृते तत् शरीरमेव भवति उभयावस्थायामपि सर्वदा अतः सर्वैः शब्दैः ब्रह्मैव तच्छरीरकतया तद्विशिष्टमेव अभिधीयते अतः सर्वशब्दैः तद्विशिष्टमेव अभिधीयते किं विशिष्टमेव ब्रह्मविशिष्टमेव अभिधीयते कैः तत्तत् शरीरकतया यत् तदानीं यत् येन शब्देन उच्यते तत् तस्य शरीरं भवति पुस्तकशब्देन उच्यते तदानीं पुस्तकशब्देन उच्यमानम् इदम् अर्थतत्त्वं कस्य शरीरं भवति एतदन्तर्यामिरूपेण विद्यमानस्य ब्रह्मतत्त्वस्य शरीरं भवति एतद् आत्मत्वेन रूपेण विद्यमानस्य ब्रह्मतत्त्वस्य तत् शरीरमेव भवति इत्यर्थः अतः स्पष्टयन्ति तत्र किमुक्तं तद्विशिष्टमेव अभिधीयते इति स्थूलचिदचिद्वस्तुविशिष्टं ब्रह्मैव कार्यभूतम् अतः तैः शब्दैः तदेव उच्यते अतः इदं कार्यभूतं किमिति चेत् ब्रह्मैव कुतः ब्रह्मशब्देनैव तत् उच्यमानं भवति कुतः तदन्तर्यामिकत्वात् तन्नियन्तृत्वात् तच्छरीरित्वात् इत्यर्थः
तद्विशिष्टमेव अभिधीयते अतः ब्रह्मैव कार्यभूतं वस्तु जगत् नाम रूप विभाग अनर्ह सूक्ष्मचिरचिद्वस्तु विशिष्टं ब्रह्म कारणं नाम रूप विभाग अनर्ह तत् कारणं तदानीमपि तत् चिरचिद्वस्तु विशिष्टमेव भवति ब्रह्म तद्ब्रह्म तु सूक्ष्मचिरचिद्विशिष्टं ब्रह्म भवति अतः तत् कारणम् इत्यर्थः इति तदेव मृत्पिण्डस्थानीयं कारणं ब्रह्म यद्वर्तते तदेव मृत्पिण्डस्थानीयं घटशरावादिरूपेण यद्भवति तत् कार्यशब्दवाच्यम् इत्यर्थः तदेव घटादिशब्दवाच्यम् इत्येवं रूपेण भवति सदेव सौम्येदमग्र आसीदेकमेवाद्वितीयम् इति तदेव उच्यते तदेव विभक्तनामरूपचिरचिद्वस्तुविशिष्टं ब्रह्मकार्यम् इति सर्वं समञ्जसम् अतः विभक्तनामरूपचिरचिद्विशिष्टं कार्यं यदा च कार्यम् इत्येवं रूपेण भवति तदानीं तद्ब्रह्मतत्त्वस्य विभागः भवति कारणावस्थायाम् एकभावः आसीत् इदानीं विभक्तनामरूप नाम्नापि विभक्तं भवति रूपेणापि विभक्तं भवति तत्तादृशम् इदं ब्रह्मतत्त्वं कार्यप्रपञ्चः इत्यर्थः इति सर्वं समञ्जसम् अतः तदानीमेव अत्र समञ्जसभावः आयाति इति चेत् योग्यसमाधानं मिथ्याकारकं समागतं भवति इत्यर्थः श्रुतिन्यायविरोधस्तु तेषां भाष्ये प्रपञ्चित इति नेह प्रतन्यते तर्हि तदानीं तत्र श्रुतयः वर्तन्ते कार्यकारणभावप्रतिपादकश्रुतयः अपि सन्ति तद्विना भेदप्रतिपादकश्रुतयः अपि सन्ति अभेदप्रतिपादकश्रुतयः अपि वर्तन्ते भेदप्रतिपादकस्मृतिवाक्यान्यपि वर्तन्ते अभेदप्रतिपादकश्रुतिस्मृतिवाक्यान्यपि वर्तन्ते अतः तदानीं कथं वक्तव्यम् इति चेत् तत्तु तत्र अवगन्तव्यं भाष्ये प्रपञ्चितमपि यदि कृत्वा अत्र तस्य अत्र विस्तारः न क्रियते इत्यर्थः श्रुतिन्यायविरोधस्तु इह न प्रतन्यते भाष्योदित अधिकरणार्थः ससूत्रविवरणः सुखग्रहणाय संक्षेपेण उपन्यस्यते भाष्योदित अधिकरणार्थः संक्षेपेण अत्र उपन्यस्यते भाष्ये नाम कोऽर्थः श्रीभाष्ये अधिकरणार्थः यः उक्तः प्रत्येकस्य अधिकरणस्य अर्थः तत्र निश्चितः स च अधिकरणार्थः अत्र उच्यते परन्तु अत्र विस्तारः न क्रियते संगृह्यते कथं संक्षेपेण उपन्यस्यते कुतः तत्र एवं रूपेण उपादनस्य किं प्रयोजनम् इति चेत् सुखग्रहणमेव प्रयोजनं संग्रहेण उपपादनं यदा क्रियते तदानीं सुखेन गृह्णातुमर्हति अवगन्तुम् अर्हति बोद्धुम् अर्हति अतः सुखग्रहणाय एवं रूपेण उच्यते इत्यर्थः संक्षेपेण उपन्यस्यते तत्र ससूत्रविवरणः सूत्रेण सह इत्यर्थः सूत्रमपि उपादाय सूत्रमपि विवृत्य उपपाद्यते इत्यर्थः प्रत्येकस्यापि सूत्रस्यापि अर्थः अत्र प्रपञ्च्यते इति इदानीमेव एतद् ग्रन्थस्य प्रतिज्ञावचनम् इत्येवं रूपेण आगतम् तत्र प्रथमपादे द्वितीयपादे तृतीयपादे इत्येवं रूपेण प्रत्येकस्य पादार्थः अत्र सङ्गृह्यते प्रथमपादे प्रधानपुरुषावेव जगत्कारणतया वेदान्ताः प्रतिपादयन्ति इत्याशङ्क्य
ಸರ್ವಜ್ಞಂ ಸತ್ಯಸಂಕಲ್ಪಂ ನಿರವಧ್ಯಂ ಸಮಸ್ತಕಲ್ಯಾಣಗುಣಾಕರಂ ಬ್ರಹ್ಮೈವ ಜಗತ್ಕಾರಣತಯಾ ಪ್ರತಿಪಾದಯಂತೀತ್ಯುಕ್ತಂ. ಪ್ರಥಮಪಾದೆ किं विषयः इति चेत् ब्रह्मतत्त्वस्य जगत्कारणत्वप्रतिपादनं. ब्रह्मैव जगत्कारणतया प्रतिपाद्यते. पूर्वपक्षरूपेण ब्रह्मभिन्नस्य जगत्कारणत्वम् आक्षिप्यते. ब्रह्मभिन्नस्य कस्य? प्रकृतेः जगत्कारणत्वम्. चेतनस्य चेतनविशेषस्य वा जगत्कारणत्वम्. वयमेव जगन्निर्मिमामः, वयमेव नगरस्य निर्माणमपि कुर्मः. क्रमशः अस्माकमेव पूर्वजाः तत्र तत्र ग्रामादीनां निर्माणं विधाय सर्वं ग्रामादिकं सम्भूय मण्डलरूपेण अभवत्. मण्डलसमुदयः एव राज्यरूपेण राष्ट्ररूपेण च अभवत् खलु. अतः निर्माणमपि अस्माकमेव समेषां चेतनानां परस्तादेव, स्वयं तु निर्मितं न भवति. अतः चेतनविशेषाणां चेतनविशेषस्य वा कारणत्वम् उपादाय यत् उच्यमानं भवति तत्सर्वमपि तिरस्कृत्य चेतनविशेषस्य वा चेतनानां वा जगत्कारणत्वं मुख्यं कारणत्वं नास्ति, अपि तु परं ब्रह्मतत्त्वस्य नारायणस्यैव इति तद्ब्रह्मैव जगत्कारणतया अत्र प्रथमाध्याये प्रथमपादे प्रतिपादयन्ति. तदानीम् अतः वदन्ति केचन तो प्रधानस्य प्रकृतेः जगत्कारणत्वं वदन्ति, केचन तो पुरुषस्य जीवस्यैव जगत्कारणत्वं वदन्ति. तत्सर्वमपि प्रतिक्षिप्य इत्यर्थः. जगत्कारणतया वेदान्ताः प्रतिपादयन्ति इति आक्षिप्य पुरुषशब्दवाच्यः अत्र जीवः इति. जीवः आक्षिप्य सर्वज्ञं सत्यसंकल्पं तत् परं ब्रह्मैव जगत्कारणं. कीदृशं परं ब्रह्म? निर्विकारं निराकारं परं ब्रह्म न, सविकारं साकारं परं ब्रह्म. अतः सर्वज्ञं सत्यसंकल्पं निरवध्यं समस्तकल्याणगुणाकरं ब्रह्मैव परमार्थः. समस्तकल्याणगुणाकरं गुणरहितमिति न, असंख्यगुणविशिष्टम्. एवञ्च निरवध्यं हेयप्रत्यनीकञ्च. एवं गुणाष्टकविशिष्टं सत्यसंकल्पत्वादि विजरो विमृत्युर्विशोको जिघत्सः इत्यादि रूपेण मुच्यमान यत् गुणाष्टकविशिष्टः. तेषाञ्च गुणानां यत् सीमापि नास्ति, निस्सीमकल्याणगुणाकरः अयं. तादृशः परमपुरुषः एव जगत्कारणम् इत्येवं रूपेण अत्र प्रतिपादयन्ति. तद्विना अन्यस्य कस्यापि जगत्कारणत्वं नास्ति इति सिद्धान्तयति इत्यर्थः. न केवलं तावदेव, तत्तादृशं जगत्कारणं जन्मस्थितिलयकारणं परं ब्रह्म जिज्ञास्यम् इत्येवं रूपेणापि प्रतिपाद्यते. अतः इदं शास्त्रम् आरब्धव्यम् इति शास्त्रारम्भसमर्थनमपि क्रियते. तत्तु एकदृष्ट्या सूत्रचतुष्टयस्य विषयः. अतः तदपि अग्रे उपपादयति. द्वितीय तृतीय चतुर्थपादेषु प्रथमाध्यायस्य द्वितीय तृतीय चतुर्थपादेषु कानिचित् वेदान्तवाक्यानि प्रधानादिप्रतिपादनपराणि इति तन्मुखेन सर्वाक्षेपमाशङ्क्य तान्यपि ब्रह्मपराणि इत्युक्तम्. द्वितीय तृतीय चतुर्थवाक्येषु
वेदान्तवाक्यानि प्रधानादिप्रतिबोधकानि प्रधानादिप्रतिपादकानि प्रधानं नाम प्रकृतिः इत्यादि इत्यर्थः नाम चेतनविशेषस्य च इत्यर्थः प्रधानादीनाम् इत्येवं रूपेण उक्तत्वात् कुत्रचित् परब्रह्म तत्त्वस्य कारणत्वं न वदति अपि तु अचेतनस्य कार्यं वदति प्रधानस्य कार्यं कुत्रचित् अचेतनं न भवति एषः चेतनः सञ्चालयति अतः विमानं चलति अन्यथा तु न चलति अतः चालकः इत्येवं रूपेण कश्चन अपेक्षितः एवं प्रपञ्चस्यापि चालकः कश्चन अपेक्षितः अतः वेदान्तवाक्यानि प्रधानस्य वा अन्यस्य कस्यापि वा चेतनविशेषस्य कारणत्वम् उपपादयति इति दर्शयति इति प्रतिपाद्य तन्मुखेन सर्वाक्षेपमाशङ्क्य यदि प्रकृतेः कारणत्वं वाक्यत्वं वेदान्तवाक्यादिकं प्रकृतेः एव प्रतिपादनं करोति यदि च वेदान्तवाक्यानि जीवविशेषस्य प्रतिपादनं करोति तदानीमपि आक्षेपं दर्शयति पश्यन्तु तन्मुखेन सर्वाक्षेपमाशङ्क्य तान्यपि ब्रह्मपराणि इत्युक्तम् अतः प्रधानपराणि वा एवञ्च चेतनविशेषपराणि वा वाक्यानि न भवन्ति यानि वाक्यानि प्रधानपराणि इत्येवं रूपेण उपपादितं यानि वाक्यानि चेतनविशेषस्य एव प्रतिपादकम् इत्येवं रूपेण उक्तं तद्वयमपि एतस्यैव कारणतः आगतमिदम् इत्येवं रूपेण चिन्तनीयम् अतः स्पष्टयन्ति अत्र प्रधानादिप्रतिपादनपराणि इति तन्मुखेन सर्वाक्षेपमाशङ्क्य तान्यपि ब्रह्मपराणि तान्यपि सर्वाणि वाक्यानि ब्रह्मपराण्येव तत्र वाक्यानि कथं वर्तन्ते इति चेत् अस्पष्टजीवादिलिङ्गकानि वाक्यानि स्पष्टजीवलिङ्गकानि वाक्यानि एवञ्च स्पष्टास्पष्ट एवं वा प्रधानादि तृतीये चतुर्थे तु प्रधानादिप्रतिपादनछायानुसारीणि च विशेषः उच्यते तत्र प्रथमपादः यो वर्तते अस्पष्टजीवादिलिङ्गानि वाक्यानि द्वितीये निरूपितानि अस्पष्टजीवलिङ्गकानि वाक्यानि नाम जीवं प्रतिपादयन्ति परन्तु जीव एव अत्र प्रतिपादिता इति वक्तुं कापि स्पष्टः सूचनाविशेषः नास्ति नाम अस्ति सूचनाविशेषः सः अस्पष्टः वर्तते अत्र उपपाद्यमानं चेतनमेव जीव एव इति प्रमाणयितुं किमपि लिङ्गं तत्र नास्ति द्वितीयपादे वा अतः तद्वदति अस्पष्टजीवलिङ्गकानि इति एवं स्पष्टजीवलिङ्गकानि वाक्यानि तत्र कानिचन वाक्यानि स्पष्टरूपेण जीवमेव प्रतिपादयन्ति जीवात्मा इत्येवं रूपेणैव वदति पुरुषः इत्येवं रूपेण उक्तं चेत् तत्तु पुरुषोऽपि भवेत् चेतनविशेषोऽपि अन्यः चेतनः अपि भवेत् नाम महाचेतनः ईश्वरः अपि भवेत् सोऽपि पुरुषशब्दवाच्यः इति कुत्रचित् स्पष्टरूपेण जीवात्मा प्रत्यगात्मा इत्येवं रूपेणैव उक्तं तत्तादृशं वाक्यमपि उपादाय अत्र प्रत्यगात्मशब्देनापि जीवविशेषवाचकशब्देनापि परं ब्रह्मैव प्रतिपाद्यं जीवो न इत्येवं रूपेण अपि उपपाद्यते सिद्धान्तः क्रियते अतः तानि वाक्यानि अत्र विचार्यन्ते नाम स्पष्टजीवलिङ्गकानि वाक्यानि तृतीये पादे विचार्यन्ते एवञ्च
ಚತುರ್ಥೇ ಪಾದೆ ಪ್ರಧಾನಾದಿ ಪ್ರತಿಪಾದನ ಛಾಯಾನುಸಾರೀಣಿ ವಾಕ್ಯಾನಿ ಇದು ಸ್ಪಷ್ಟಮಪಿ ನ ಅಸ್ಪಷ್ಟಮಪಿ ನ ಅನಾದಿ ಪ್ರತಿಪಾದನೆ ಪ್ರಧಾನಾದಿ ಚೇತ್ ಪ್ರಧಾನಂ ಜೀವಃ ಇತ್ಯಾದಿ ಪ್ರಧಾನ ಅನಾದಿ ಜೀವಃ ಅನಾದಿ इति न प्रधान अनादि प्रतिपादक ना एक्स्ट्रा आ गया प्रधानादि प्रतिपादक प्रधानादि प्रतिपादन छायानुसारीणि वाक्यानि प्रधानस्यैव प्रतिपादनं करोति परन्तु तत् वस्तुतः तद्वाचकशब्दो वा अन्यो वा नास्ति तत्र परन्तु तच्छायानुसारीणि वाक्यानि वर्तन्ते तेषां वाक्यानां विचारः तत्र क्रियते एवञ्च अस्पष्टजीवलिङ्गकवाक्यविचारः द्वितीये पादे स्पष्टजीवलिङ्गकवाक्यविचारः तृतीये पादे एवञ्च प्रधानादिप्रतिपादनछायानुसारि वाक्यविशेष प्रतिपादन प्रतिपादनञ्च चतुर्थे पादे क्रियते इत्यर्थः एवञ्च अग्रे तत्र अतः प्रथमेऽध्याये सर्वं वेदान्तवाक्यजातं यावत् संकल्पं वेदान्तवाक्यजातं सार्वज्ञसत्यसङ्कल्पत्वादियुक्तं ब्रह्मैव जगत्कारणतया प्रतिपादयति इति स्थापितम् अतः प्रथमाध्याये किं प्रतिपादितमिति चेत् प्रथमाध्याये जगत्कारणतया प्रतिपादयति इति स्थापितं ब्रह्मैव जगत्कारणतया प्रतिपादयति किं वाक्यं वेदान्तः वेदान्तवाक्यजातं वेदान्तवाक्यजातं ब्रह्मैव जगत्कारणतया प्रतिपादयति पश्यतु प्रथमपादस्य प्रथमे अध्याये ब्रह्मतत्त्वस्य कृते एव जगत्कारणत्वं तद्भिन्नस्य अन्यस्यापि न भवितुमर्हति इति उपपाद्य तदग्रे पादत्रये स्थूणालिखनन्यायेन स्पष्टतर जीवादि लिङ्गकवाक्यानि यानि वर्तन्ते तेषां विमर्शः कृतः अनेन स्पष्टरूपेण जगत्कारणतया प्रतिपाद्यमानं ब्रह्मैव तद्भिन्नः अन्यः कोऽपि जगत्कारणरूपेण भवितुं नार्हति देवताविशेषोऽपि न परदेवतापि न चेतनोऽपि न चेतनविशेषोऽपि न प्रधानं तु सर्वथा न इति तेषां कारणत्वं सर्वथा तिरस्कृत्य केवलस्य एतस्य अखिलहेयप्रत्यनीकस्य समस्त कल्याणगुणाकरस्य परं ब्रह्मतत्त्वस्य कारणत्वं प्रतिपादितं सकलजगत्कारणकारणं परं ब्रह्मैव इति प्रथमाध्यायस्य पूर्ण अर्थ अनुसन्धानेन स्फुटः अध्यायार्थः निश्चितः भवति इत्यर्थः। अतः प्रथमेऽध्याये वेदान्तवाक्यजातं ब्रह्मैव जगत्कारणतया प्रतिपादयति इति स्थापितं। कीदृशं तद्ब्रह्म इति चेत् सर्वज्ञसत्यसङ्कल्पत्वादियुक्तं सर्वज्ञसत्यसङ्कल्पत्वादियुक्तं एतत् अत एव किमुक्तं मया सर्वज्ञसत्यसङ्कल्पत्वादि युक्तम् इदं परं ब्रह्म इत्येवं रूपेण प्रतिपादितम् अत एव इदं जगत्कारणं भवितुमपि अर्हति। सर्वज्ञता नास्ति सत्यसङ्कल्पत्वमपि नास्ति तर्हि सम्पूर्णं जगत् कथं सृजति?
ज्ञानमस्ति चेदेव खलु तद्विषयकं सृष्ट्यादिकं भवति। यथा उपनेत्रज्ञानं वर्तते मयि, तर्हि अहम् एतस्य उपनेत्रस्य निर्माणार्थं प्रयत्नं कृत्वा सफलो भवामि, जनको भवितुमर्हामि। प्रपञ्चविषयकज्ञानं वर्तते चेदेव प्रपञ्चस्य जनकः सः परमात्मा, परं ब्रह्म, पूर्णपुरुषोत्तमः नारायणः भवितुमर्हति। अतः तत् स्पष्टयन्ति अत्र जगत्कारणतया प्रतिपादयति इति स्थापितं। द्वितीये अध्याये तस्य अर्थस्य दुर्धर्षणत्वप्रतिपादनेन दृढिमा उच्यते। द्वितीयाध्याये तस्य अर्थस्य, कस्य अर्थस्य? प्रथमाध्याये प्रतिपादितस्य अर्थस्य, जगत्कारणब्रह्मतत्त्वस्य इत्यर्थः। जगत्कारणतया प्रतिपादितस्य ब्रह्मतत्त्वस्य दुर्दर्शनत्वप्रतिपादनेन दृढिमा उच्यते। इदं परं ब्रह्मतत्त्वं दुर्दर्शनं कथमपि नष्टं भवितुं नार्हति। एतदेव प्राप्यम्, एतदेव अवगन्तव्यम्, एतद्विना अन्यः मार्गः नास्ति। अतः एतस्य दुर्दर्शनत्वप्रतिपादनेन पूर्वोक्तम् अर्थतत्त्वं दृढं भवति। किम् अर्थतत्त्वं? जगत्कारणत्वरूपम् अर्थतत्त्वं। कस्य? परब्रह्मतत्त्वस्य। परब्रह्मतत्त्वस्य जगत्कारणत्वरूप अर्थतत्त्वं दृढं भवति द्वितीये अध्याये इत्यर्थः। कथं द्वितीये अध्याये तद् दृढं भवति? यत् तस्य पादस्य अर्थानुसन्धानं कुर्मः चेत् अग्रे ज्ञायते। अतः स्पष्टयति तत्र प्रथमपादेः साङ्ख्यादिस्मृतिविरोधात् न्यायविरोधाच्च प्रसक्तो दोषः परिहृतः। तत्र साङ्ख्यादिस्मृतिविरोधः दर्शितः। कुत्र? परब्रह्मतत्त्वस्य जगत्कारणत्वविषये। परब्रह्मतत्त्वस्य यत् जगत्कारणत्वं प्रतिपादितं प्रथमे अध्याये स्थूलालिखनन्यायेन स्पष्टरूपेण, तद्विषये साङ्ख्यादीनाम् आक्षेपः आगतः। जगत्कारणत्वं तु तस्य न प्रकृतेः इत्येवं रूपेण। अतः साङ्ख्यादीनां स्मृतिविरोधः दर्शितः। एवञ्च केवलं साङ्ख्यादीनाम् इति न, न्यायविरोधश्च दर्शितः। नैयायिकाः अपि जगत्कारणत्वं प्रतिपादयन्ति, परन्तु जगत्कारणत्वं ब्रह्म नैयायिकैः प्रतिपाद्यमानं परब्रह्मतत्त्वस्य केवलं निमित्तकारणत्वरूपमेव। अतः न्यायविरोधोऽपि आगतः। तदपि उपपाद्य न्यायविरोधश्च विरोधाच्च प्रसक्तः यः दोषः वर्तते, अत्र तु समवायी असमवायी निमित्तरूपकारणत्रयम् इदमेव इत्येवं रूपेण उच्यते। निमित्तकारणमित्येवं रूपेण उच्यते एव न। समवायकारणमपि उपादानकारणमित्येवं रूपेण उच्यते। अतः उपादानकारणमपि इदमेव, निमित्तकारणमपि इदमेव। अतः अभिन्ननिमित्तोपादानत्वम् इत्येवं रूपेण उच्यते। अतः उक्तेन अनेन एषः दोषः दूरीकृतो भवति। कः दोषः? नैयायिकैः उक्तः दोषः, जगत्कारणत्वविषयकदोषः। जगत्कारणत्वविषये यत् तेषां प्रतिपादनं वर्तते तत् दूरीकृतं भवति। प्रसक्तो दोषः तत्र परिहृतः। द्वितीये साङ्ख्यादिस्मृतिविरोधः दर्शितः। साङ्ख्यः, योगः, साङ्ख्ययोगः इत्यादीनां स्मृतिविरोधः। तस्यैव आदरणीयता स्थिरीकृता प्रक्षेपमुखेन। अग्रे कुत्र? साङ्ख्यादि वेदबाह्यपक्षप्रतिक्षेपमुखेन। साङ्ख्यः यः पूर्वतने प्रोक्तः तद्विना अत्र साङ्ख्यादि इत्यनेन योगिनः अपि ग्राह्यः।
ते एवम् अन्येषामपि बौद्धादीनां वा अन्येषां वा क्यों किमर्थमिति चेत् तेषां तु ते तु वेदबाह्याः अतः वेदबाह्यपक्षप्रतिक्षेपमुखेन वेदबाह्यरूपेण विद्यमानानां च एतेषां पक्षाणां प्रतिक्षेपः कृतः कृत्वा तस्यैव आदरणीयता स्थिरीकृता कस्यैव ब्रह्मतत्त्वस्यैव कीदृशस्य जगत्कारणत्वेन रूपेण प्रतिपादितस्य तस्य ब्रह्मतत्त्वस्य आदरणीयता एव अभ्युपगता स्थिरीकृता तृतीयचतुर्थयोः नाम अध्याययोः इत्यर्थः अग्रे सारी तृतीयचतुर्थयोः पादयोः नाम द्वितीयाध्यायस्य तृतीयचतुर्थयोः पादयोः वेदान्तवाक्यानाम् अन्योन्य विप्रतिषेधादिदोषगन्धाभाव अभावख्यापनाय वियदादीनां ब्रह्मकार्यताप्रकारः विशोध्यते अत्र अग्रे ब्रह्मकार्यताप्रकारः विशोध्यते ब्रह्मतत्त्वस्य कृते कार्यत्वं भवति खलु ब्रह्मतत्त्वात् इदं कार्यं ब्रह्मतत्त्वस्यैव इदं कार्यं जगत् कार्यं जगत् इति चेत् तदानीं पृथिवी आपः तेजः जलम् आकाशं सर्वमपि तत्कार्यम् इत्येवं रूपेण भवति परन्तु एतावत्पर्यन्तम् आकाशम् अवकाशम् इत्येवं रूपेण विद्यमानं यद्वर्तते तत् नित्यम् इत्येवं रूपेणैव चिन्तयामः तदनुगुणत्वेन रूपेणैव नैयायिकैः अपि प्रतिपादितं शब्दस्य आश्रयरूपेण विद्यमानम् इदम् आकाशं यद्वर्तते इदम् आकाशतत्त्वम् अवकाशतत्त्वम् अवकाशः अस्ति चेदेव खलु सृष्ट्यादिकं भवति यथा परं ब्रह्म नित्यं तत्त्वं तथा इदम् अवकाशरूपम् आकाशमपि नित्यं तत्त्वम् इत्येवं रूपेण ते उपपादयन्ति तत्तादृशम् अर्थतत्त्वं वेदान्तविरुद्धं यतोहि वेदान्तः स्पष्टरूपेण सच्छब्दवाच्यात् परं ब्रह्मतत्त्वात् एव इदं निखिलं जायते सर्वम् इत्युक्तं तत्र एकमपि परित्यज्य अन्यत् सर्वमेव परं ब्रह्म सृज्यम् इत्येवं रूपेण नोच्यते निखिलमपि न केवलं तावदेव स्पष्टरूपेण उपनिषद्वाक्यमेव वदति तस्माद् आकाशः सम्भूतः आकाशात् वायुः इत्यादिरूपेण अतः आकाशः सम्भूतः इत्युच्यते उत्पन्नः इत्यर्थः यदि नित्यः इत्युच्यते तर्हि वेदविरोधः भवति अतः तत्तादृशानां पक्षाणां युक्त्या अत्यन्तं बलिष्ठानां पक्षाणां तेषां वेदान्तवाक्योक्त अर्थतत्व आधारेण प्रतिक्षेपः क्रियते अतः स्पष्टयन्ति अत्र तृतीये पादे तृतीयचतुर्थयोः पादयोः ब्रह्मकार्यताप्रकारः केषां वियदादीनां वियत् नाम आकाशम् आकाशादीनामपि कार्यताप्रकारः वायुः अपि कार्यः एव आकाशमपि कार्यमेव जलमपि तेजस्तत्त्वमपि निखिलमपि ब्रह्मकार्यमेव अतः ब्रह्मकार्यताप्रकारः एव तत्र विशोध्यते अन्योन्य विप्रतिषेधादिदोषगन्धभाव अभावख्यापनाय किमर्थं यद् उच्यते इति चेत् शास्त्रे एव अन्यत्र एवम् उच्यते अन्यत्र एवम् उच्यते चेत् परस्परप्रतिषेधः भवति खलु भवान् तत्पक्षं प्रतिषिध्य इदमेव अर्थदत्तम् इत्येवं रूपेण चिन्तयति आपाततः ज्ञानवेलायां पूर्वं नाम वेदान्तप्रवेशात् पूर्वम् आकाशं नित्यम् इत्येवं रूपेण यावदुक्तं तत्सर्वं तु स्पष्टरूपेण एवमेव इत्येवं रूपेण निश्चितमासीत् यदा च वेदान्तवाक्यानां विचारः कर्तुम् आरब्धः तदानीमेव वैज्ञानिकदृष्ट्या अपि इदम् आकाशतत्त्वं सृज्यमेव भवति नित्यं भवितुं नार्हति इत्येवं रूपेण चिन्तयितुं शक्यते कथम् इति चेत् निखिलमपि तत्त्वं पाञ्चभौतिकम् इति चेत् पञ्चभूतात्मकं
सर्वत्रापि पञ्चभूतानि वर्तन्ते इदं शरीरं केवलं पार्थिवम् इत्येवं रूपेण नैयायिकाः ब्रुवन्ति परन्तु इदं पाञ्चभौतिकं पञ्चभूतानाम् अवस्थितिरस्ति जलांशोऽपि अस्ति आकाशांशोऽपि अस्ति अवकाशः अपि अस्ति वायुः अपि अस्ति तत्सर्वं वर्तते इति कृत्वैव इदम् एतत् तादृशं पाञ्चभौतिकरूपेण कार्यं करोति एवञ्च एतादृशं पाञ्चभौतिकं स्थूलरूपेण विद्यमानं सृष्टं भवति चेत् तत्पूर्वं सूक्ष्मम् अपि भवेत् सूक्ष्मादेव स्थूलस्य सृष्टिः भवति अतः जलसृष्टिर्वा भवतु तेजसृष्टिर्वा भवतु तत्सर्वमपि पाञ्चभौतिकमेव जले जलांशः अधिकः अन्ये च अंशाः चत्वारः अल्पाः एवञ्च वायौ वायुवंशः अधिकः तद्भिन्नाः अन्ये चत्वारः अंशाः अल्पाः तदेव पञ्चीकरणप्रक्रिया त्रिवृत्करणप्रक्रिया इत्यादिरूपेण उपपादिता वैज्ञानिकपद्धत्या एव दर्शिता अत्र सर्वत्रापि पञ्चभूतादिकं वर्तते चेत् इतोपि सूक्ष्मावस्था वायुवस्था तत्रापि पाञ्चभौतिकत्वमेव तत्पूर्वावस्था सूक्ष्मावस्था परमसूक्ष्मावस्था आकाशावस्था आकाशाद्वायुः अत्यन्तं सूक्ष्मात् आकाशात् एव किञ्चित् स्थूलः वायुः तस्मात् किञ्चित् स्थूलं जलं तस्मात् सर्वथा स्थूलम् इदं पृथिवी तत्त्वं पाञ्चभौतिकं घनीभूतद्रव्यरूपेण भौतिकस्वरूपरूपेण अत्र अवस्थितं भवति सृष्टं भवति अतः इदम् आकाशतत्त्वमपि सर्वदा विद्यमानं न भवति इदमपि अनित्यमेव कस्मात् जायमानं विद्यते परब्रह्मतत्त्वात् इत्येवं रूपेण मन्दं मन्दम् एतत् तत्त्वं वैज्ञानिकस्वरूपेण नाम प्रक्रियया अवगन्तुम् अर्हति तदानीं तु नैयायिकैः उक्तं यद्वर्तते तत् योग्यं नास्ति इति चिन्तयति अतः स्पष्टयन्ति यत्र तेषु विषयेषु यदि अन्योन्यविप्रतिषेधादिदोषः वर्तते परस्परं प्रतिषेधदोषः तादृशदोषगन्ध अभावम् एतस्मिन् उच्यते कस्मिन् परब्रह्मतत्त्वे कारणवाच्ये कारणे जगत्कारणे तत्ख्यापनाय वियदादीनामपि ब्रह्मकार्यत्वं वक्तव्यं वियदादिकमपि ब्रह्मकार्यमेव स्यात् तदानीमेव तत् परब्रह्म इत्याकारकं सर्वथा विप्रतिषेधादि दोषगन्धं भवति दोषगन्धरहितं भवति अन्यथा ब्रह्मतत्त्वेन सह अन्यदपि एकं तत्त्वं नित्यरूपेण वर्तते इत्येवं रूपेण सिद्धं भवति तर्हि ब्रह्मैव सदैव अग्रे अद्वितीयम् आसीत् इति वक्तुं न शक्यते आकाशतत्त्वस्यापि विद्यमानत्वात् तदानीं तत् परब्रह्मतत्त्वस्य यत् उपपादनं वर्तते तत् दोषपूरितमित्येवं रूपेण स्यात् अतः तत्तादृशस्य परब्रह्मतत्त्वस्य उपपादनत्वं दर्शनीयं ख्यापनीयम् इत्येतदर्थम् अत्र वियदादीनां ब्रह्मकार्यताप्रकारः विशोधितः कार्यताप्रकारः कीदृशः इत्येवं रूपेण शोध्य नाम स्पष्टरूपेण प्रकाशपुरस्सरम् प्रतिपादनपुरस्सरम् अत्र समुपदर्शितम् इत्यर्थः कुत्र तृतीयचतुर्थयोः पादयोः अनेन अध्यायद्वयार्थः विशदीकृतः अग्रे तत्र तृतीये पादे तर्हि विशोधनं कृतं पादद्वये इत्युक्तं तर्हि तृतीये पादे किमुच्यते चतुर्थे किमुच्यते इति पुनः अपेक्षितं चेत् तदपि विस्तार्य दर्शयन्ति अत्र आचार्याः सङ्गृह्य उपपादयन्ति तृतीये पादे च चिदचित्प्रपञ्चस्य ब्रह्मकार्यत्वे सत्यपि अचिदंशस्य स्वरूपान्यथा भावेन कार्यत्वं चिदंशस्य स्वभावान्यथा भावेन ज्ञानसङ्कोचविकासरूपेण कार्यता उदिता तृतीये पादे चिदचित्प्रपञ्चस्य ब्रह्मकार्यत्वं तु स्पष्टम् अयं प्रपञ्चः ब्रह्मकार्यरूपेण वर्तते ब्रह्मकार्यो भवति चेदपि
ब्रह्मकार्यं चेतनांशोऽपि ब्रह्मकार्यम् अचेतनांशोऽपि ब्रह्मकार्यः अचेतनांशोऽपि परन्तु अचेतनस्य ब्रह्मकार्यत्वम् इति चेत् स्वरूपपरिणामः भवति चेतनांशस्य स्वरूप कार्यम् इत्येवं रूपेण भवति चेत् स्वभावपरिणामः भवति इति तदपि स्पष्टयन्ति चिदंशस्य स्वरूपान्यथाभावेन कार्यत्वम् चिदंशस्य स्वभावान्यथाभावेन कार्यत्वं स्वभावः कः चिदंशस्य ज्ञानमेव ज्ञानशक्त्यादिकं यद्वर्तते तस्य विकासः भवति ज्ञानस्यैव अवस्थान्तरं खलु अन्यत् सर्वमपि अतः ज्ञानसङ्कोचादिविकासरूपत्वेन कार्यता उदिता चतुर्थे पादे कुत्र द्वितीयाध्यायस्य चतुर्थे पादे तत्रापि ब्रह्मकार्यताप्रकारः एव उक्तः कथमुक्तः चेत् तदुच्यते जीव उपकरणानाम् इन्द्रियादीनाम् उत्पत्ति तदेव आकाशाद् वायुः वायोरः इत्यादि उच्यते पाञ्चभौतिकसृष्टिः परन्तु तत्पूर्वं किं भवति तेषाम् इन्द्रियादीनामपि सृष्टिः भवति तन्मात्रादीनामपि सृष्टिः भवति तत्सर्वं क्रमेण कथं भवति इति दर्शयन्ति यद् जीव उपकरणानाम् इन्द्रियादीनाम् उत्पत्तिक्रमाः प्रथमेन अध्यायद्वयेन मुमुक्षुभिः उपास्यं निरस्तनिखिलदोषगन्धम् अनवधिकातिशय असङ्ख्येयकल्याणगुणगणं निखिलजगदेककारणं ब्रह्म इति प्रतिपादितम् इति प्रथमेन उत्पत्तिप्रकारः इति प्रथमेन इति कुत्र उच्यते चतुर्थे तु उत्पत्तिप्रकारः इति प्रथमेन अध्यायद्वयेन आहत्य प्रथमेन अध्यायद्वयेन इत्यर्थः अत्र चतुर्थे जीव उपकरणानाम् उत्पत्तिप्रकारः अपि दर्शितः तेनापि ब्रह्मकार्यताप्रकारः विशोधितः ब्रह्मकार्यम् इदं जगत् कथं भवति इति चेत् आकाशात् वायुः इति तु उक्तम् आकाशात् कथं भवति यद् शब्दतन्मात्रात् भवति शब्दतन्मात्रं कस्मात् भवति इति चेत् तदानीं तत् किमस्ति प्रकृतेः परस्तात् भवति प्रकृतिः कथं भवति बुद्धेः परस्तात् भवति बुद्धिः कथं भवति अहङ्कारात् भवति अहङ्कारं कस्मात् भवति मनसः परस्तात् भवति एवं रूपेण प्रत्येकमपि सृष्टिक्रमं कस्मात् मनः कस्मात् भवति जीवात् भवति जीवः कस्मात् भवति ब्रह्मतत्त्वात् भवति इति तस्य सृष्टिक्रममपि वैज्ञानिकक्रमेण स्पष्टरूपेण उपपादनार्थं स च क्रमः अपि तत्र उपदर्शितः आहत्य अध्यायद्वयेन किमुक्तमिति चेत् इदं परं ब्रह्म समस्तकल्याणगुणागरम् अखिलहेयप्रत्यनीकं समस्तजगत्कारणम् इति उपपादितं नाम समस्तजगत्कारणतया प्रतिपाद्यमानं परं ब्रह्म हेयप्रत्यनीकं समस्तकल्याणगुणाकरम् इति अध्यायद्वयेन प्रतिपाद्यते इत्यर्थः आहत्य अध्यायद्वयस्य अयमर्थः इत्येवं रूपेण तत्र अध्यायार्थः पादार्थः एवञ्च अध्यायद्वयार्थः अपि अत्र दर्शितः तदग्रे उत्तरेण द्वयेन नाम उत्तरेण ब्रह्म अध्यायद्वयेन किमुच्यते तत्तादृशं जगत्कारणं परं ब्रह्म निखिलहेयप्रत्यनीकं परं ब्रह्म समस्तकल्याणगुणाकरं परं ब्रह्म तस्य उपासनप्रकारः उच्यते अध्यायद्वयेन उपासनप्रकारः एवञ्च तत्फलं किं मोक्षः मोक्षस्य स्वरूपं तत्फलभूतमोक्षस्वरूपं च चिन्त्यते तत्र तृतीयस्य प्रथमपादे इति अग्रे अनन्तरं पश्यामः अग्रिमे वर्गे तो श्वः कथमपि अध्यायद्वयस्य अर्थः कः इति स्वतः स्ववाक्येन तत्र भवद्भिः उपवादनार्थं प्रयत्नः आस्तेयः भवतु कामं प्रथमं तमिळ् भाषायाम् अनन्तरं संस्कृतभाषायां तदानीमपि भवितुमर्हति एकवारं स्पष्टं भवति चेत् अनन्तरं
भाषा तत्र प्रतिबन्धिका न भवति, उपपादनं कर्तुं शक्यते। इदानीमेव वक्तुं अस्तु, कुर्वन्तु तर्हि, क्लेशो नास्ति।